ओम नमो अनते भगवते श्रीमते वास्तुनिग्रह द्वादश गण प्रवेश सकल ज्ञान पवित्र सर्वज्ञ संवेशिद्धावंताय परमात्मने परम सुखाय लग्न व्याप्ताय अनंत संसार चक्र परिवर्तनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय त्रिलोक संग्रहाय सत्य ज्ञान सत्य ब्राह्मणे धर्मेंद्र ब्राह्मण मंडित है ऋषि का श्राप श्राप का प्रमुख संभव सर्वनाशनाय घाति कर्मनाशनाय अघाति कर्मनाशनाय अपवादम छिन्न देव मृत्यम अतिकामं रतिकामं लालसाग्निमयं सर्वेन्द्रियं सर्वमोहिनीयं सर्वकर्माष्टकम्। ओम सुदर्शन महाराजं चक्रम एक विक्रम तेज वर्ष शौर्य वीर शांतिं कुरु कुरु सर्वजनानंदनं सर्वभव्यानंदनं सर्वगोकुलानंदनं सर्वग्राम नगर खेट करवट मटक बंधन धुना संवाहिनंदनं सर्वलोकानंदनं सर्वदेशानंदनं सर्व यजमानंदनं सर्वमुदकहन हृदय पच पच कीटं कीटं शीघ्रं शीघ्रं एव त्रिशूले केशो व्याधि व्यसन भजितम् अभयं क्षेममारोग्यं स्वस्तिरस्तु विधेति क्षेमस्तु कोलगोत्रधानधानं चंद्र पूज्य मल्लिनाथ वर्धमान पुष्पदान सीतानाम मनुष्य पुत्र नवीनाथ पासना दिव्यनिवासी शांत्यस्तु। शिव है, सर्व विघ्न विनाशन है, सर्व रोगा मृत्यु विनाशन है, सर्व परक्रम शत्रु विनाशन है, सर्व छामड़ा विनाशन है। ओम राम ह्रीं रम नमः अस्य ओस नमः। सर्व देश चतुर्वे संचयित धर्मे सर्व विश्वस्त धैर्यं संधरकृत परिवारस्य है श्रीमान नाजय जैन जी, आशीष जैन जी, अयान सेन जी, नीलम जैन जी, अंकिता जैन जी, गौर सिटी ग्रेटर नोएडा निवासी सपरिवारस्य श्रीमान गौरव जैन जी, रजनी जैन जी, मेरू जैन जी, सोनपुरा निवासना सपरिवारस्य आकाश जैन जी, अच्छे जैन जी, अभिषेक जैन जी, सविता जी, रिंकी जी, शुभम जी, ममता जी, मंजू जी, दीप्ति जी, समस्त संतान आवेदन परिवारस्य श्याम समस्त ज्ञानधन गुरुकुल परिवारस्य व्याधिं निरन्तो व्याधिं निरन्तो व्याधिं निरन्तो सर्व शांतिं कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु वश स्वाहा स्वाहा स्वाहा। शान्ति शिरोकृतजिनेश्वरि शासिनानां शान्तिः निरन्तर तपोविभावितानां शान्ति कसायिने जुम्बदिवेमानां शान्ति शिवाओ महिमानुपगतानां सम्बोधिकानां प्रतिपालकानां यदेन्द्र सामान तपोधनानां ते षष्ठि शिवरोषिणाज्ञा करोतु शान्ति भगवै जिनेन्द्रं करोतु शान्ति भगवै जिनेन्द्रं करोतु शान्ति भगवै जिनेन्द्रं करोतु शान्ति भगवै जिनेन्द्रं। बोली 24।